तितिक्षन्ति त्वा सोम्यासः सखायः सुन्वन्ति सोमम् दधति प्रजांसि तितिक्षन्ते अभिषस्तिम् जनानामिन्द्रत्वदा कश्चन हि प्रकेतः न ते दूने परमाचिद्रजाम् स्यादु प्रजा हि हरिवो हरिभ्याम् स्थिराय वृष्णे सवना कृते माजन्ताग्रावाणः समिधाने अग्नौ इन्द्रः सुशिप्रो मघपातरुद्र महाव्रातस्तु विकोर्मिर्घावान् यदुग्रोधाभाधितो मत्येषु क्वा अत्यादे वृषभवीर्याणि त्वम् युष्माच्चावयन्यच्युतान्येको वृत्राचरसि जिघ्रमाणः तमद्या वा पृथिवी पर्वतासोऽनुव्रता जनिमीते वतस्थुः उता भजे पुरुहूतश्रवोभिरेको दृढमापदो वृत्रः सन् इमे चेदिन्द्ररोदसी अपारे यत्सम् गृह्णामघवन् काशिरित्ते प्रसूत इन्द्रप्रवता हरिभ्याम् प्रते वज्रः प्रवृणन्ने शत्रून् जहि प्रतीचो अनूजः पराचो विश्वम् सत्यम् क्रीणुहि विष्टमस्तु यस्मै धाजुरधामर्त्याजा भक्त्यम् यद्भजते गेह्यामंसः भद्रात इन्द्रसुमतिर्घृताची सहस्रधारा पुरुहूतराजिः सहदानम् पुरुहूतक्षियन्तमहस्तमिन्द्रसम्पीनः कुणारुम् अभिवृत्तम् वर्धमानम् पियारुमपादमिन्द्रतमसा जगन्थ निशामनामीशिरामिन्द्रभूमिम् महीमपाराम् सदने ससत्थ अस्तभ्राद्याम् वृषभो अन्तरिक्षमर्षन्तापस्तयेह प्रसूताः अलाकृणो बलयिन्द्रव्रजोगोः पुराहन्तोर्भयमानो व्यार सुगान्पथो अकृणोन्निरजेगाः प्रावन्वाणीः पुरुहूतम् धमन्धीः एको द्वे वसुमती सबीची इन्द्रापप्रो पृथिवीमुदद्याम् उदान्तरिक्षादभिनः समीकयिषो रथीः सयुजः सूरवाजान् दिशः सूर्यो नमीनादिप्रतिष्ठा दिवे दिवे हर्यस्वप्रसूताः संयजानलध्वन आदितस्वैर्विमोचनम् गृणुते तत्त्वस्य तिरक्षन्दपुषसो यामन्नक्तोर्विवस्वत्यामहि चित्रमणीकम् विश्वे जानन्ति महिनायदा गादिन्द्रस्य कर्म सुकृता पुरूणि मयुज्योतिर्निहितम् वक्षणा स्वामा भक्वम् च रतिबिभ्रती गौः विश्वाम् स्वात्मसंहृतमुश्रियायाम् यत्सीमिन्द्रो अदधाद्भोजनाय इन्द्रदृह्ययामकोशा भुवन् यज्ञाय शिक्षगृणते सखिभ्यः दुर्मायवो दुरेवामत्यासो निषङ्गिनो रिपवो हन्त्वा सह सङ्घोषः शृण्वेवमैरमित्रैर्जहीन्येष्वसनिन्तपृष्ठा दृष्टे मधस्ताद्विरूजासहस्वजहि रक्षो मघवन् रन्दयस्व उद्बृहरक्षः सह मूलमिन्द्रभिश्च मध्यम् प्रत्यग्रम् शृणीः आजीवतः सललोकम् जगर्थ ब्रह्मद्विषेतपूषिम् हेतिमस्य स्वस्तयेः वाजिभिश्च प्रणेतः संयन्महीरिष आसत्सि पूर्वीः रायो मन्दारो बृहदस्यामास्मे अस्तु भग इन्द्रप्रजावान् आनो भरभगमिन्द्रद्युमन्तम् निते देष्णस्य धीमहि प्ररेके पूर्वजीव पप्रथे कामो अस्मे तमाप्रेण वसुपते वसूनाम् इमम् कामम् वन्दयागोभिरस्वैश्चन्द्रवताराधसा पप्रथश्च स्वर्यवो मतिभिस्तुभ्यम् विप्रायिन्द्रायवाहः कुशिकासो अक्रन् आनो गोत्र
गोत्रादर्द्रिहि गोपदेगाः समस्मभ्यम् सनयो यन्तु वाजाः दिवक्षा असि वृषभसत्यदुष्मोऽस्मभ्यम् सुमघवन् बोधिगोदाः सुनम्भुवेम मघवानमिन्द्रमस्मिन् भरे नृतमम् वाजसातौ शृण्वन्तमुग्रमूतये समत्सुघ्नन्तम् रत्नानि सञ्चितम् धनानाम् सा सद्वन्निर्दुहितम् नप्त्यङ्गाद्विद्वादस्य दीधीतिम् सपर्यन् पिता यत्र दुहितस्येकमृञ्जान् संसग्ने नमनसा दधन्वे न जामयेतान् वो रिक्तमारैश्चकारगर्भम् सनितुर्निधानम् यदि मातरो जनयन्तवह्नि मन्यः कर्ता सुकृतो रण्यरुन्धन् अग्निर्जज्ञे जुह्वा आरेजमानो महस्पुत्रा ऋषस्य प्रजक्षे महान् गर्भो मह्या जातमेषाम् मही प्रवृद्धर्यस्वस्वयज्ञैः अभिजैत्रीरसनन्दस्पृधानम् महिज्योतिस्तमसो निरजानन् सञ्जानतीः प्रत्युदायन्नुषा सत्पतिर्गमामभवदे गजीन्द्राः वीणौ सतीरभिधीरा अदृन्दन् प्राचाहिन् मन्मनसा सप्तविप्राः विश्वामविन्दन् पथ्यामृतस्य प्रजानन् मिथ्यानमसा विवेश विनद्यति शरमा रुग्लमद्रेर्महिपासः पूर्वम् सद्यः कः अग्रण्यः सुपद्यक्षराणामच्छारमम् प्रथमाजानदीगात् अगच्छतु विप्रथमः सखीयन्न सूदयः सुकृते गर्भमद्रीः शशानमर्योजिपभिर्मखस्यन्नथा भवतिर्गीराः सद्यो अर्चन् सदस्सदः प्रतिमानम् पुरो भूर्विश्वा वेदजनीमाहन्ति शुष्णम् प्रणो दिवः पादवीर्गव्युरर्चन् सखासखीन्द्रमुञ्चन्निरपद्यात् निगौ यदा मनसा सेतुरर्कैः कृण्वानासो अमृतत्वाय गातुम् इदम् चिन्नसदनम् भूर्येषाम् येन मासाम् अशीषासन् कृतेन सम्पश्यमानामदन्नभिस्वम् पयः प्रत्नस्य वेदसो दुहानाः विरोधसि अतपद्घोष येषाम् जाते निष्ठामदधुर्घोषो वीरान् स जातेभिर्वृत्रः सेतु हव्यैरुदुश्रिया असृजनिन्द्रो अर्कैः पुरोच्यस्मै घृतवद्भरन्तीमधुस्वात्मदुदुहेजेन्यागौः पित्रे चक्रः सदनम् समस्मै महित्विषीमः सुकृतो विहिख्यन् विष्कभ्रन्तस्कम्भनेनाजनित्री आसीना भूर्ध्वम् रभसम् विमिन्वन् मही यदि धिषणासिस्नथेधात् सद्यो वृथम् विद्वा अम्रोदस्योः गिरो यस्मिन्ननवद्याः समीचीर्विश्वा इन्द्रायतवीषीरनुत्ताः मह्यादे सख्यम् वस्मि शक्तिरावृत्रघ्ने नियुतो यन्ति पूर्वीः मयि स्तोत्रमवागन्नसूरेरस्माकम् सुमघवन् बोधिगोपाः मयि क्षेत्रम् पुरश्चन्द्रम् विविद्वानादित्सखिभ्यः शरतम् समैरत् इन्द्रो गृभिरजनद्येद्यानः साकम् सूर्यमुषसम् गातुमग्निम् अपश्चिदेश विभ्वो ओदमूना प्रसध्रीचीरसृजद्विश्वश्चन्द्राः मध्वः पुनानाः कविभिः पवित्रैर्युभिर्हिन्वन्त्यक्तुभिर्धनुत्रीः अनुकृष्णे वसूधिते जिघाते उभे सूर्गस्य मन्थनाभिजत्रे पर्यत्ते महिमानम् व्रजध्ये सखाय इन्द्रकाम्या ऋजिप्याः
पतिर्भववृत्रहम् सोनृतानाम् गिराम् विश्वाजुर्वृषभो वयोधाः आनो दै सख्येभिः शिवेभिर्महान् महीभिरोतिभिः सरण्यन् तमङ्गिरस्वन्नमसा सपर्यन्नव्यम् कृणोभि सन्न्यासे पुराजाम् द्रुहोभिधाय बहुना अदेभिः स्वस्य नो मघवन् सातयेधाः यः पावकाः प्रदता अभूवन् स्वस्ति नः पिबर्हि बालमासाम् इन्द्रत्वम् रचिरः पाहि नो ऋषो मक्षु गृणिः गोजितो नः अदे दिष्टवृत्रः गोपदीर्घा अन्तः कृष्णा ऋषैर्धामभिर्गात् रसोनुतादिशमानऋतेन दुरश्च विश्वा अवृणोदभस्माः सुरम्भूवेम मघवानमिन्द्रमस्मिन् भरे ऋतमम् वाजसातौ शृण्वन्तमुग्रमूतये समत्सुगृहन्तम् रत्नानि सञ्चितम् धनानाम् इन्द्रसोमम् सोमपते पिबेवम् माध्यम् दिनम् सवनम् चारुयत्ते प्रपृच्छासि प्रेमघवन् विजीषन् विमुच्य हरी इहमादयस्व गवासिनम् मन्थिनमिन्द्रशुक्रम् विभासोमम् नरिमादे मदाय ब्रह्मकृता मारुतेन गणेन सजोषा रुद्रैस्त्रिपदा वृषस्व ये ते सुष्णम् ये तवीषीमवर्धन्नर्च्छन्त इन्द्रमरुतस्तवोजाः माध्यम् दिने सवने वज्रहस्तपिबा रुद्रेभिः सगणः सुशिप्र त इन्द्रस्य मधुमद्विविप्र इन्द्रस्य शर्धो मरुतोज आसन् येभिर्वृत्रस्येषितो विवेदा मर्मणो मन्यमानस्य मर्म मनश्वदिन्द्रसवनम् जुषानः पिबासो मंसस्वते वीर्याय सामवृत्स्वहर्यस्व यज्ञैः सरण्युभिरपो अर्णासि सर्षि तमपो यद्धवृत्रम् जघन्वात्याङ्गिमप्रासृजः सर्पवाजौ शयानमिन्द्रतरतापथेन बभ्रिवाम् सम्परि देवीरदेवम् यजामयन्नमसा वृद्धमिन्द्रम् बृहन्तमृष्टमजरम् युवानम् यस्य प्रिये मम दुर्यज्ञयस्य न रोदसी महिमानम् ममाते इन्द्रस्य कर्म सुकृता पुरूणि वृतानि देवानमीनन्ति विश्वे दाधारजः पृथिवीम् द्यामुते माम् जजान सूर्यमुषसम् सुदंसाः अद्रोघसत्यम् तमतन्न हि त्वम् सद्यो यज्जातो अपि वोह सोमम् नद्याव इन्द्रतमसस्तवोजो नाहानमासाः शरदो वरन्त त्वम् सद्यो विवो जात इन्द्रमदाय सोमम् परमे व्योमन् यद्धद्या वा पृथिवी आविवेशीरथा भवः पूर्व्यः कारुधायाः अहन्नहिम् परिचयानमर्णवो जायमानम् तु विजाततव्यान् न ते महित्वमनुभूतदद्योर्यदन्यजास्मिज्ञा आक्षामवस्थाः यज्ञो हित इन्द्रवर्धनो भूदुतः प्रियः सुतसोमोऽभिजेधाः यज्ञेन यज्ञमापयज्ञयः सञ्यज्ञस्ते वज्रमहिहत्य आवत् यज्ञेनेन्द्रमपसा चक्रे अर्वागीयम् सुम्नाजनव्यासेव वृत्याम् यस्तोमेभिर्वा वृधे पूर्वेभिर्यो मध्यमेभिरुतनूतनेभिः निपेषयन्माधिषणाजिदानस्त्ववैः पुरापार्यादिन्द्रमह्नाः अम्भसो यत्र पीपरज्जसा नो नामे मयान्तमुभये हवन्ते आपूर्णो अस्य कलशस्वाहासेक्ते वकोशम् सिसिचेऽपि बध्यै समुप्रिया आववृत्रन्मदायम् प्रदक्षिणितभिलोमास इन्द्रम्
नत्वा गभीरः पूरभूतसिन्धर्नाद्राजः परिषन्तो वरन्त मिथ्यासखेभ्य इषितो यदिन्द्रादृढम् चतुरोजोगव्यमूर्वम् सुरम्भूवेम भगवानमिन्द्रमस्मिन् फले नृतमम् वाजसातौ शृण्वन्तमुग्रमूतये समत्सघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् प्रपर्वतानामुसतीरुपस्थादस्मे जिवविषीते हासमाने गावेव शुभ्रे मातरारिहाने विपाक्षदुद्रीपयसा जवेते इन्द्रेषिते प्रसवम् भिक्षमाणे अच्छा समुद्रम् रथ्येव यातः समाराणे ऊर्मिभिः पिन्वमाने अन्यावामन्यामप्येति शुभ्रे अच्छा सिन्धुम् मातृतमामजा संविपासमुर्वीम् सुभगामगन्म वत्समीव मातरा संविहाने समानम् योनिमनो सञ्चरन्ति येन भयम् वयसा पिन्वमाना अनुयोनिम् देवकृतम् चरन्ति न वर्तवे प्रसवः सर्गदक्तः किंयुर्विप्रो नद्यो जोहवीति रमध्वम् वेव च से सोम्याजरुता वरीरुपमुहूर्तमेवैः प्रसन्धुमच्छा बृहतीमनीषाभस्युरह्वे कुशिकस्य सूनुः इन्द्रो अस्मारदद्वज्रबाहुरपाहन् वृत्रम् पारिधिम् नदीनाम् देवो नयत्स पितासु पाणिस्तस्य भयम् प्रसवेयामहुर्वीः प्रवाच्यम् सस्वधा वीर्या अन्तरिन्द्रस्य कर्मयदहिम् विभृश्चत् विवज्रेण परिषदो जघानायन्नापोजनमिच्छमानाः एतद्वचो जरितर्माभिमृष्टा आयत्ते घोषानुत्तराजुगानि मुक्थेषु कारो प्रतिनो जुगस्वमानो निकः पुरुषत्रा नमस्ते वोढस्वसारः कारवे शृणोत ययौ वो दूरादनसारथेन निषूनमध्वम् भवता सुपाराधो अक्षाः सिन्धवः श्रोत्याभिः आदेकारो शृणवामापचांसि ययाथ दूरादनसारथेन निदेनम् सैप्याने भजोषामर्यायेव कन्या सस्वचैते यदङ्गत्वा भरताः सन्तरे युर्गव्यम् ग्रामयिषित इन्द्रदूतः हर्षादः प्रसवः सर्गदर्गावो वृणे सुमतिम् यज्ञयानाम् अतारिषर्भरता गव्यवः समभक्तविप्रस्सुपतिम् नदीनाम् प्रविन्मध्वमिषयन्ति सुनाथा भक्षणा प्रणध्वम् जातसीभम् उद्बभूर्मिः संज्ञाहन्त्वा भोजोक्त्राणि मुञ्चत मादुष्कृतो येन साज्ञौ सुनमारताम् इन्द्रः पूर्भिदादिरद्दासमर्कैर्विदद्वसुर्दयमानो विशत्रून् ब्रह्मज्योतस्तन्वा वावृधानो भूरि दात्रावृणद्रोदसी उभे मखस्य देतभिषस्य प्रज्योतिर्यम् निमाजममृताय भूषन् इन्द्रक्षितीनामसिमानुषीणाम् दिशाम् दैवीनामुत पूर्वजावा इन्द्रो वृत्रमवृणोच्छर्दनीतिप्रमाजिनाममिनाद्वर्पणीतिः अहन्यम् समुसधर्पणेष्वाविद्धेनागृणोद्राम्याणाम् इन्द्रस्वर्षा जनयन्नः निजिगाजोषिभ्यः प्रदाना अभिष्टिः प्रारोचयन्मन वेगेतुमन्नामविन्दज्योतिर्बृहतेरणाय इन्द्रस्तु च बर्हणा आविवेश नृवद्दधानो नर्याः पुरूणि अचेदयद्धिय इमा चरित्रे प्रेमम् वर्णमदिरच्छुक्रमासाम्
महानीपनयन्त्यस्येन्द्रस्य कर्म सुकृता पुरोणि विजलेन विजनान् संविवेडमायाभिर्दस्योऽङ्ग्रविभो अद्योजाः युधेन्द्र मह्नावरीवश्चकारदेवेभ्यः सत्तादिश्चर्षणिप्राः विवस्वतः सदाने अस्य तानि विप्राः भुक्तेभिः कवयो गृह्णन्ति सत्रासाहं वरेण्यं सहोदां सवां संस्वरवश्च देवीः ससानयः पृथिवीं द्यामुदे मामिन्द्रं मदन्त्यनुधीरनासः ससानाद्याम् उत सूर्यम् ससानेन्द्रः ससानपुरुभोज सङ्गाम् हिरण्ययमुत भोगम् ससानहत्वेदस्योन्प्रार्यम् वर्णमावत् इन्द्रवोषधीरसनोदः निवनस्पतीम् रसनोदन्तरिक्षम् बिभेदबलम् नूनुते विवाचोधा भवद्दमिताभिक्रतूनाम् शृणम्भूवेम मघवानमिन्द्रमस्मिन् भरे ऋतमं वाजसातौ शृण्वन्तमुग्रमूतये समत्सुघ्नन्तम् वृत्राणि सञ्चितम् धरानाम् तिष्ठा हरीरथा युज्यमाना याहि वायुर्न निजितो नो अच्छ इवास्यन्तो अभिसृष्टो अस्मे इन्द्रस्वाहाररिमा देवदाय उपाजिरापूरुहूताय सप्ती हरीरथस्य धूर्ष्वायूनज्मि द्रवद्यथा संभृतम् विश्वतश्चिदुपेमम् यज्ञमावाहात इन्द्रम् उपोनयस्व वृषनाथ पुष्पोतेम वत्त्वम् वृषभस्वधावः गसेतामस्वामिमूचे हसोना दिवे दिवे सदृशीरद्धिधाराः ब्रह्मणाते ब्रह्मयुजायुनज्विहरीसखायासधमाद आसु स्थिरम् रथम् सुखमिन्द्राधितिष्ठन् प्रजानन् विद्वान् उपायाहि सोमम् माते हरिवृषणाभीतपृष्ठा निरीरमन्यजमानासो अन्ये अत्यायाहि सस्वतो भयन्तेरम् सुतेभिः कृणवामसोमैः तवायम् सोमस्त्वमे ह्यर्वाम् सस्वत्तमम् सुमना अस्य पाहि अस्मिन् यज्ञे बर्हिष्या ऋषद्यादधिष्वेमम् जठर इन्दूरिन्द्र स्तीर्णन्ते बर्हिः सुत इन्द्रसोमः कृताधाना अत्तवेते हरिभ्याम् ततोऽगसे पुरुषाकाय कृष्णे मरुत्वते तुभ्यम् राता हवींषि इमम् नरः पर्वतास्तुभ्यमापस्समिन्द्रगोभिर्मधुमन्तमक्रन् तस्यागत्या सुमनारिष्ववाहि प्रजानन् विद्वान् तस्या अनुस्वाह यावयो मरुता इन्द्रसोमेये त्वामवर्धन्न भवन् गणस्ते तेभिरेतम् सुजोषा वावसानो ओग्नेः पीर्व जिह्वया सोमामिन्द्र इन्द्रविवस्वधया जित्सुतस्याग्नेर्वा पाहि जिह्वया यजत्र अध्वर्योर्वा प्रयातम् सक्रहस्ताद्धोदर्वा यज्ञम् हविषो जुषस्व सुरङ्गोवेम मघवानमिन्द्रमस्मिन् भरे ऋतमम् वाजसातौ शृण्वन्तमुग्रमूतये समत्सुघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् इमामूषप्रभृतिम् सातये धास्वच्छस्व दूतिभिर्यादमानः सुते सुदेवावृधे वर्धनेभिर्यः कर्मभिर्महद्भिः शुश्रूतोऽभूत् इन्द्राय सोमाः प्रतिभो विदानार्भुर्येभिर्वृषपर्वाविहायाः प्रयम्यमानान् प्रतिशुर्भाजेन्द्रविवृषधूतस्य कृष्णाः इवावर्धस्व तव घासुता स इन्द्रसोमास प्रथमा कुते मे यथा विवः
पूर्व्याम् इन्द्रसोमाम् एवापाहि पन्यो अद्यानवीयान् महानमत्र वृजने विरप्स्यु उग्रम् समः पत्यते धृष्मोजाः नाहविव्याज पृथिवी च नैनम् यत्सोमासो हर्यस्वममन्दन् उग्रो वा वृधे वीर्याय समाचक्रे वृषभः काव्येन इन्द्रो भगो वाजता अस्य गावः प्रजायन्ते दक्षिणा अस्य पूर्वीः प्रयत्सिन्धवः प्रसवम् यथा यन्नापः समुद्रम् वत्स्येव जग्मुः अतश्चिदिन्द्रः सदसो वरीयान्यदीम् सोमः प्रणति दुग्धो अंसुः समुद्रेण सिन्धवो यादमाना इन्द्राय सोमम् सुषूतम् फलन्तः अंसुम् दुहन्ति हस्तिनो भरित्रैर्मध्वः पुनन्ति धारया पवित्रैः हृदायेव कुक्षयः सोमधाराः समीविव्या च सवना पुरूणि अन्नायदिन्द्रः प्रथमाव्यास वृत्रम् जघन्वावृणीत सोमम् आतुघरमागीरे तत्परिष्ठाद्विद्माहित्वा वसूपतिम् वसूनाम् इन्द्रयत्ते माहीनम् तत्रमस्त्यस्मभ्यम् तद्धर्यस्वप्रयन्धि अस्मे प्रयन्धिमघवन् ऋजेषन्निन्द्र राजो विश्ववारस्य भूरेः अस्मे शतम् सरदो जीवसेधा अस्मे वीराक्षस्वद इन्द्रशिप्रिन् सुरङ्गोवेव मघवानमिन्द्रमस्मिन् भरे नृतमम्बाच सातौ शृण्वन्तमुग्रमूतये समत्सुघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् मात्रहत्याय सवसे मृतनाशाह्याय च इन्द्रत्वा वर्धयामसि अर्वाचीनम् सुते मनभुतचक्षुः सतक्रतो इन्द्रः कृण्वन्तु वाघताः नामानि ते सदक्रतो विश्वाभिर्गीर्भिरीमहे इन्द्राभिमातिशाह्ये पुरुष्टुतस्य धामाभिः सतेन महयामसि इन्द्रस्य दर्शने धृताः इन्द्रम् वृत्राजहन्तवे पुरुहूतमुपब्रुवे भरेषु वाचसातये वाजेषु सासहिर्भवत्वामीमहे सतक्रतो इन्द्रवृत्राजहन्तवे द्युम्नेषु पृथनाज्ये प्रत्सुतोर्षस्रवस्सु च इन्द्रसाक्ष्वाभिमातिषु सुष्मिन्दमन्नभूतये द्युम्निनम् पाहि चाग्रेविम् इन्द्रसोमम् सतक्रतो इन्द्रियाणि सतक्रतो जाते जनेषु पञ्चसु इन्द्रतानि ताव्रेणे अगन्निन्द्रस्रवो बृहद्युम्नम् दधिष्वदुष्टरम् उत्ते सुष्मम् तिरामसि अर्वावतो नागह्यथो शक्रपरावथाः लोको यस्ते अद्रिवलिन्द्रेह ददागाहि अभिदष्टेव दीधयामनीषामत्यो न भाजी सुसुरोजिहानः अभिप्रियाणि मर्मृ सत्पराणि कवीम् गच्छामि सन्दृशे सुमेधाः इनादवृच्छजनी मा कवीनाम् मनो धृतः सुकृतस्तक्षदद्याम् इमाभूते प्रण्यो ओ वर्धमानामनो माता अधनुधर्मानिग्मन् निषेवयत्र गुह्यादधानाभुतक्षत्राय रोदसी समञ्जन् सम्मात्राभिर्ममिरे ये वरुर्वी अन्तर्मही समृते धाजसेदुः आदिष्ठम् तम् परिविश्वे अभूषाञ्क्षयो वसानश्चरति स्वरोचिः महत्तद्वृष्णो असुरस्य नामा विश्वरूपो अमृतानि तस्थौ असूतपूर्वो वृषभोऽध्यायानि मा अस्य सुहृदः सन्ति पूर्वीः
दिवो न पाता विदधस्य धीभिः क्षत्रम् राजाना प्रतिवो दधाते त्रीणि राजाना विदधे पुरूणि परिविश्वानि भूषधस्तदांसि अपश्यमत्र मनसा जघन्वान् मृते गन्धर्वान् वायुकेशान् तजन्वस्य वृषभस्य धेनोराणामभिर्ममिरे सज्ञङ्गोः अन्यदन्यदसूर्या अम्बसा नानिमाजिनो ममिरे रूपमस्मिन् तजन्वस्य स वितर्नकिर्मे हिरण्ययी ममतिम् जामसि श्रेत् आसुष्टुति रोदसी विश्वबिन्वे अपि वयोषा जनीमानि वव्रे युवम् रत्नस्य साधथो महो यद्दैवी स्वस्तिः परिणस्यातम् गोपाजिह्वस्य तस्थुषो विरूपा विश्वे पश्यन्ति माजिनः कृतानि शृणम् भूमेम मघवानमिन्द्रमस्मिन् भरे कृतमम् वाजसातौ शृण्वन्तमुग्रमूतये समत्सुघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् इन्द्रम् मतिर्हृदा वच्यमानाच्छापतिम् स्तोमदष्टाजिगाति याजाग्रेभिर्विदधे सस्यमानेन्द्रयत्ते जायते विद्धिकस्य दिवश्चिता पूर्व्या जायमाना विजाग्रेभिर्विदधे सस्यमाना भद्रावस्त्राण्यर्जुनावसाः नासेयमस्मे स न चाभित्याधीः यमाचिरत्रायमसूदसूदजिह्वाजा अग्रम् पतताह्यस्थात् वपुंषि जातामि सुना स चेते तमोहनातपूषो बुद्धयेता न कीरेषाम् निन्दितामत्येषु ये अस्माकम् पितरो गोषु योधाः इन्द्रायेषाम् ब्रह्मितामाहीनाभानुद्गोत्राणि ससृजे दंसरावान् सखाः यत्र सखीभिर्नवग्मैरभिज्ञा सत्त्वाभिर्गानुग्मन् सत्यम् तदिन्द्रो दशभिर्दशग्भैः सूर्यम् विवेदतमशिक्षियन्तम् इन्द्रो मधुसम्भृतमुस्यायाम् पद्मद्विवेदसभवन्नमेकोः गुहाहितम् गुह्यम् गूढमप्सुहस्ते दधे दक्षिणे दक्षिणावान् ज्योतिर्वृणीततमसो विजानन्नारे स्यामदुरितादभीके इमा गिरः सोमपाः सोमवृद्धजुषस्वेन्द्रपुरुतमस्य कारोः ज्योतिर्यज्ञाय रोदसी अनुष्यादारे स्यामदुरितस्य भूरेः भूरे जिद्धितो जतो मत्यस्य सुपारासो वसवो बर्हणावत् सुनम् भूमेव मघमानमिन्द्रमस्मिन् भरे कृतमम् वाजसातौ शृण्वन्तमुग्रमूतये समत्स्वघ्नन्तम् वृत्राणि सञ्चितम् धनानाम् भद्रम् नो अभिवादयमनाः ॐ हरिः ॐ इन्द्रत्वा वृषभम् वयम् सुते सोमे हवामहे सपाहि मध्वो अन्धसः इन्द्रक्रतुविदम् सुतम् सोमम् हर्यपुरुष्टुत विभावृषस्वदादृपिम् इन्द्रप्रणोधितावाहनम् यज्ञम् विश्वेभिर्देवेभिः तिरस्तवानविस्पते इन्द्रसोमाः सुता जिमेतभप्रयन्ति सत्पते क्षयम् चन्द्रास इन्द्रवः दधिष्वा जठरे सुतम् सोममिन्द्रवरेण्यम् तवद्युक्षास इन्द्रवः निर्वणः पाहिनः सुतम् मधोर्धाराभिरज्यसे इन्द्रत्वादातमिद्यसाः अभिद्युम्नानि बलिन इन्द्रम् सजन्ते अक्षीता वीत्वी सोमस्य वावृधे अर्वावतो न आगाहि परापतश्च वृत्रहन् इमाजूषस्व नो गिराः
यदन्तरापरावतमर्वावतम् च हूयसे इन्द्रेह तदागाहि आतुन इन्द्रमध्यग्भुवानः सोमपीतये हरिभ्याम् याह्यद्रिवः सत्तो होदानरिद्वियस्ति स्थिरे बर्हिरारुषक् अयुज्रान् प्रातरद्राजः इमा ब्रह्मवाह क्रियन्ता बर्हिः सीद दीहिसूरपुरोलासम् प्रारन्धि सवनेषु न येषु स्तोमेषु वृग्रहन् उक्थेष्विन्द्रगिर्वणः मदयः सोमपामुरम् रिहन्ति सपसस्पतिम् इन्द्रम् वत्सन्नमातराः समन्द्रस्वाह्यन्धसो राधसे तन्वामहे न स्तोतारम् निदेकरः वयमिन्द्रत्वायवो हविष्मन्तो जरामहे उदत्तमस्मयुर्वसो मारे अस्मद्विमुचो हरिप्रियार्वाम् याहि इन्द्रस्वधावो मत्स्रेह अर्वाञ्चन्त्वा सुखे रथे वहतामिन्द्रकेशिना घृतस्नो बर्हिरासते उपनः सुतमागहि सोममिन्द्रगवासिनम् हरिभ्याम् यस्ते अस्मयो तमिन्द्रमधगागहि बर्हिष्ठाम् रामभिः सुतम् कुपिन्वस्य धृप्नवाः इन्द्रमिच्छा गिरोममाच्छा गुरुषितायितः आवृते सोमपीतये इन्द्रम् सोमस्य पीतये स्तोमैरिह वामहे उक्थेभिः कुपिदागमत् इन्द्रसोमाः सुताजिमेताम् दधिष्वसतक्रतो जठरे वाजिनीवसो विद्माहित्वा धनञ्जयम् वाजेषु दधिषङ्कवे अधाते सुम्नमीमहे इममिन्द्रगवासिरम् जवासिरम् च नः पिब आगत्या वृषभिः सुतम् तुभ्येदिन्द्रस्वभोक्ये ये सोमम् चोदामि भीतये एषरारन्तु ते हृदि त्वाम् सुतस्य पीतये प्रक्रमिन्द्रहवामहे कुशिकासो अपस्यवाः आयाह्यर्वामुपबन्धुरेष्ठास्तवेदनः प्रतिवस्त्वमपेयम् प्रियासखायाविभुचोपबर्हिस्त्वाभिमेहव्यवाहो हवन्ते आयाहि पूर्वीरतिचषणीराम् हर्य आशिषमुपनो हरिभ्याम् इमाहित्वा मतयस्तोमदष्टा इन्द्रहवन्ते सख्यम् जुषाणाः आनो यज्ञम् नमो वृधम् सजोषा इन्द्रदेवहरिभिर्याहितूयम् अहम् जित्वा मतिभिर्जोहवीमि घृतप्रजाः सधमा देवधूनाम् आदत्वा मेधा वृषणावहातो हरिसखाया सुधुराः स्वङ्गाः ध्यानावदिन्द्रः सवनम् जुषानः सखा सख्यः शृणवद्वन्दनानि कुविन्मा गोपाङ्करसेजनस्य कुविद्राजानम् भगवन् विजेषिन् कुविन्मर्षिम् बभिवांसम् सुतस्य कुविन्मेवस्वो अमृतस्य शिक्षाः आत्मा बृहन्तो हनयो युजान अर्वागिन्द्रसधमादो वहन्तु प्रयेद्विदाधिपरिञ्जन्त्यादास्तु संवृष्टासो वृषभस्य मूराः इन्द्रपिबवृषधूतस्य वृष्णायन्ते स्वेन पूषते च भार यस्य मतेच्छावयसि प्रकृष्टिर्यस्य मते अपगोत्राववर्थ शृणुवेव मघवानमिन्द्रमस्मिन् भरेणुतमम् वाजसातौ शृण्वन्तमुग्रमूतये समत्स्वघ्नन्तम् वृत्राणि सञ्जितम् धनानाम् अजन्ते अस्तु हर्यतः सोमः हरिभिः सुतः
दुषाण इन्द्रहरिभिर्नागह्यादिष्टहरितम् रथम् हर्यन्नुषसमर्चयः सूर्यम् हर्यन्न रोचयः विद्वांश्चिकित्वान् हर्यस्ववर्धस इन्द्रविश्वा अभिश्रियाः यामिन्द्रो हरिधायसम् पृथिवीम् हरिवर्पसम् अधारयद्धरितोर्भूरिभोजनम् यजोरन्तर्हरिश्चरत् यज्ञानो हरितो वृषा विश्वमाभादिरोचनम् हर्यस्वो हरितम् धत्तायुधमा वज्रम् बाह्वोर्हरिम् इन्द्रो हर्यन्तमर्जूनम् वज्रम् शुक्रैरभिवृतम् अपावृणोद्धरिभिरद्रिभिः सुतमुद्गा हरिभिराजत आमन्त्रैरिन्द्रहरिधर्याहि मयूररोमभिः मा त्वागे चिन्यमन्विन्नपासिनोति धन्वे वतामीः वृत्रघातो बलम् वृजः पुरान् धर्मो अपामजः स्थादारथस्य हर्यो रभिस्वर इन्द्रो दृढाचीदारुजः गम्भीराङ्गूदधीङ्ग्रीवक्रतुम् पुष्यसि गायीव प्रसु गोपायवासम् धेनवो यशा हृतम् कुल्यायीवासत आनस्तुजम् प्रयम् भराम् सन्न प्रतिजानते वृक्षम् पक्वम् फलमङ्कीवधूनिहीन्द्रसम्पारणम् वसु स्वयिरिन्द्रस्वरालासि स्मद्दिष्टिः स्वयासस्तरः समावृधानभोजसा पुरुष्टुतभवानः शुश्रवस्तमः युध्मस्य ते वृषभस्य स्वराजमुग्रस्य योनस्तवीरस्य घृष्वेः अदूर्ययो भद्रिणो वीर्या आनीन्द्रश्रुतस्य महतो महानि महाकाशिमहिषवृष्णेभिर्धनस्पृतग्रसगमानो अन्यान् एको विश्वस्य भुवनस्य राजा स योधया चक्षयया च जनान् प्रमात्राभिरिचेरोचमानः प्रदेवेभिर्विश्वतो अप्रदीतः प्रज्ञादिव इन्द्रः पृथिव्या प्रोरोर्महो अन्तरिक्षादृजीषी उरुङ्गभीरम् जनुषाभ्यो उग्रम् विश्वव्या च समभतम् नादीनाम् इन्द्रम् सोमासप्रतिवे सुदातः समुद्रम् न स्रवता विशन्ति यम् सोमामिन्द्रपृथिवीद्या वा गर्भन्न माता बिभृतस्त्वाया तन्ते हिन्वन्ति समूते मृगम् त्वध्वर्यवो वृषभपातवावु मरुत्वाङ्गिन्द्रवृषभोरणाय पिपासो मनुष्वधम् मदाय आसिञ्जस्व जठरे मध्वभूर्मिम् त्वम् राजासि प्रतिवः सुतानाम् सजोषा इन्द्रसगणो मरुद्भिः सोमम् विववृत्तः सूरविद्वान् जहि सद्रोऽङ्गपमृधो नुदस्वाथा भयम् गृणिः विश्वथो नः उत ऋतुभिर्ऋतुवाः पाहि सोममिन्द्रदेवेभिः सखीभिः सुतम् नाः आभजो मरुतो ये त्वाहन् वृत्रमदस्तुभ्यमोजाः ये त्वा हि हत्ये मघवन्नबद्धम् येषाम् परे हरिभो ये कविष्टौ ये त्वा नूनमनुमदन्ति विप्राप्युरेन्द्रसोमम् सगनो मरुद्भिः मरुत्वन्तम् वृषभम् वा वृधानवकामारिम् दिव्यम् सासमिन्द्रम् विश्वासाहपवसे नूतनायो